श्रीगुरुभ्यो नमः। हरि ओम। चूर्णिक मंत्रपठनम्। प्रत्यष्टाशीति सहस्राणां द्विजगुरुदैवच्यानां पुरोहतोहतमहदन्नधर्निसाद्रपासवाणिसमेरणवैश्रणश्रीकराणाम् आयुष्मतकमलासनस्य सकलदुरितनिवारणपारायणस्य आद्यन्तरहितस्य गौरीमनोवल्लभस्य सर्वसफलप्रदायकस्य सत्यसन्दस्य हरिश्चन्द्रस्य तेजस्य वितरणेनानन्दकरस्य श्रीरामचन्द्रस्य प्रज्ञा गुरोः मृगुण्डमुनेन पुण्डरीकमार्ताण्डस्य मार्कण्डेय शतपोनिष्ठस्य वसिष्ठस्य दुर्वारवीर्यस्य कृतवीर्यस्य कुलवीर्यस्य कार्तवीर्यस्य अंभोर्दिकुम्भरे विजृम्भणस्तम्भनस्य कुम्भसम्भवस्य अपारावारस्य पारापारस्य श्रीशैलश्रीनिवासादि कैलासादीनाम् अमन्दमकरन्दबिन्दुसन्दोहनिष्यन्दसुन्दरमन्दार हरिचन्दनादीनाम् चिन्तामणिजनमणिकौस्तुभादीनाम् रमणीतमणीकरणरमणीयमणिभूषणानाम् सार्वारतरणीनाम् कामधेनुप्रभृतीनाम् जयनूनाम् यमनीयमासनप्राणायामकृत्यस्थाहारध्यानाधारणसमाध्यष्टाङ्गयोगनिष्ठागरिष्ठानाम् वसिष्ठबालकीयवाल्मीकव्यासा गच्छात्रयम् वरीषसुखसौरगकश्यपकण्ववात्सा जनकौण्डिन्यपृत्सवरासरश्रीवत्सशल्यसाण्डिल्यजमदग्निपुण्डरीकविश्वामित्रगौतमनारदादि मुख्यमुनीनाम् रविशशिकुजबुधगुरुशुक्रशनिराहुकेतुनवग्रहाणाम् अस्मिन्यादिनक्षत्राणाम् ऋग्यजुस्सामाधर्वणवेदानाम् काव्यनाटकालङ्कारपुराणन्यायजलैशेषकव्याकरणभाट्टप्रभाकरतर्कवेदान्तादिशास्त्राणाम् अंगभंगकलिंगकाश्मीरकाम्बोज सौवीर सौराष्ट्र महाराष्ट्र मगधमाल नेपाल केरल चोल पांचाल गौड़ मलयाल सिंहल द्रविड़ द्राविड़ कर्नाट नाट कर्वाट मरवाट पानाट अनाट पांड्यपुलीन्दांध्र होणदशात्मभोज कुक्कुरु गुरुगांधार विदर्भ विदेह बहुविक बर्बर केकय कौशल कुंतल किरात स्वरसेन मत्सेन टिंक कुंकण मत्समुद्र पार्श्व गुर्जर यावन जालांध्र साल्वजेति सिंधु वच्चाच्यपन देशानाम् अरुंधती लोपामुद्रा अहल्या अनसूया द्रौपदी दमयंती तारा सीता भगवती प्रभृति सतीनाम् आशाभाजां पुण्यभाजां गजानां द्विजानाम् ब्रह्मणश्चतुर्मुखानाम् परमेश्वरश्च पंचमुखानाम् सप्तकुलपर्वतानाम् अष्टद्वीपानाम् नवग्रहाणाम् दशावताराणाम् एकादशरुद्राणाम् द्वादशादित्यानाम् त्रयोदशविश्वेषाम् पंचदशाहुतीनाम् षोडशकलानाम् अष्टादशपुराणानाम् अष्टादशजातिशास्त्र जम्बो प्रक्ष्वास्वत्तकपित्तसालन्यगोदार्जनचूत औदम्बरतिन्दुकुदुन्त्रिणीनिम्बजम्बीरक्रमकनारिकेळपनसदाळकदिरकर्जूवेत्र वेणुवेमादिवनस्पतीनाम् कलहार मल्लिका जाजी कदम्बकेसरी कमलकाञ्चनादि पुष्पजातीनाम् माणिक्यनीलवैढूर्यकौमेदिकमरतमौक्तिकपुष्यरागप्रवालादि महानिधीनाम् वीणा वेणु मृदङ्गडिण्डमटमरकशङ्करिश्रवणादिवाद्यविशेषाणाम् पट्टमान् चित्रवेत्र उदयरागचिनी चिनेम्बरादिति गोलकस्त्राणाम् सालंकृत दिव्यावरणभूषित पुण्य श्रीभिर्ब्राह्मणानाम् अभिघ्नकृत श्रीविनायक प्रसादेन श्री उमा महेश्वर प्रसादेन अनयोर्दम्पत्योः इक्षुक्षेरदजमधिकृत गुणगौरोजन इंगुजीरक हरिद्रामरीत्यादि सर्वंशधरसरसस्यानि सर्वमङ्गलानि मङ्गलकराणि भवेयुः। तिथिवार मुहूर्त जन्म नक्षत्र लग्न होरद्रेकाण नवां सत्वादशां सत्रिंसां सकानाम् निरन्तरमनुकूल स्वभावः शुभ एकादशस्तार फलदा वरदा सुप्रीता सुप्रसन्ना सुमुहूर्ता भवन्तो ब्रुवन्तो ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयताम् ध्रुवम् ध्रुवाः पर्वता इमे ध्रुवो राजा विसामयः इहैवै दिमाव्यादिष्टाः पर्वत इव विसाजलिः इन्द्र इवेह पुत्रः तिष्ठाः अपः क्षेत्राणि सञ्जयन्नो इन्द्रयेणमदीदरतु ध्रुवम् ध्रुवेण हविषा तस्मै देवा अधिब्रुवन् अयञ्च ब्रह्मणस्पतिः विवाहमुहूर्तः सुमुहूर्तो अस्तु। सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्त आनुकूल्यताबलसिद्धिरस्तु।